अभिवादने अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DT न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी शंघाई सहयोग संघटन शिखर सम्मेलनाय चीनदेशस्य द्विदिवसीय यात्राक्रमे। तावत् तियान्जिन् नगरे अद्य चीनदेशस्य राष्ट्रपतिना समं कुर्यात् असौ द्विपक्षस्तरीयम् उपवेशनमपि। प्रधानमंत्री अद्य प्रातः 11:15 मन की बात इत्येतेन कार्यक्रमेण देशवासिभिः साकं स्वमनोगतान् विचारान् संविभाजयेत्। आकाशवाणी दूरदर्शनयोः सर्वासु वाहिनीषु भवेत् मन की बात इत्येतस्य कार्यक्रमस्य नूतनाङ्कस्य प्रसारणम्। केन्द्रीय गृहमन्त्री अमित शाहः अद्य अहमदाबाद नगरे जनरक्षक परियोजनानां कुर्यात् उद्घाटनम्। विविधेषु सार्वजनिक कार्यक्रमेषु अपि असौ तत्र भवेत् सम्मिलितः। इस्राएल देशेन यमन देशस्य राजधान्यां सना इत्यत्र कृतं वायव्यम् आक्रमणम्। आक्रमणे हूती विद्रोहिणां प्रधानमन्त्रिणम् अहमद अल रहावी इत्येतं समेत्य अनेक मन्त्रिणां मृत्युः। अपि च चिराग शेट्टी सात्विक साईराज इत्येतयोः युगलेन विश्व बैडमिण्टन् प्रतियोगितायां विजितं कांस्यपदकम्। प्रतियोगितायाम् एतस्यां वारद्वयं पदकविजेतृदलं जातं भारतीययुगलम् एतत्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेन्द्र मोदी जापान देशस्य द्विदिवसीयायाः स्वीययात्रायाः समाप्तेः परं चीनदेशस्य यात्राक्रमे तियान्जिन् नगरं सम्प्राप्तवान्, यत्र असौ शंघाई सहयोग संघटन शिखर सम्मेलने भागं गृह्णीयात्। तियान्जिन् नगरस्य बिन्हाई इत्याख्ये अन्ताराष्ट्रिय विमानस्थानके सम्प्राप्तस्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः स्वागतं चीनदेशस्य उद्योग सूचना प्रविधिमन्त्री ली लेचेंग इत्यसौ अथ तियान्जिन् नगरस्य प्रशासनिकः निदेशकः यू युनलिन इत्यसौ अथ भारते चीनदेशस्य राजदूतः शू फेई होंग इत्यसौ च सम्मिल्य कृतवन्तः। अद्य तावत् तियान्जिन् नगरे चीनदेशस्य राष्ट्रपतिना समं द्विपक्षस्तरीयम् उपवेशनमपि प्रधानमन्त्री नरेन्द्र मोदी कुर्यात्। ततः शंघाई सहयोग संघटन शिखर सम्मेलने प्रधानमन्त्री नरेन्द्र मोदी जागतिकान् नेतॄन् सम्मिल्य क्षेत्रीय सुरक्षा संपर्क सतत विकास वैश्विक सहयोगादिषु विषयेषु चर्चां कुर्यात् इति सबलम् अनुमीयते। ध्यातव्यमस्ति यत् पञ्चमः क्रमः एषः यदा शंघाई सहयोग संघटन शिखर सम्मेलनं चीनदेशे समायोज्यमानमस्ति। तावत् ह्यः तियान्जिन् नगरस्य वाण्डा विस्ता इत्याख्ये वसतिगृहे प्रधानमन्त्रिणः नरेन्द्र मोदिनः भारतीयसमुदायेन भव्यं स्वागतं विहितम्। चीनदेशस्य कलाकाराः प्रधानमन्त्रिणः नरेन्द्र मोदिनः स्वागतार्थं भारतीयवाद्ययन्त्राणां साहाय्यं स्वीकृत्य वन्दे मातरम् इति गीतं प्रस्तुतवन्तः। तदनु कलाकारैः भरतनाट्यम्, ओडिसी, कथक इत्येतानि नृत्य प्रदर्शनानि अपि पुरस्कृत्य प्रधानमन्त्रिणः मोदिनः हार्दिकं स्वागतं विहितम्। इतः पूर्वं भारत-जापानगतं सम्बन्धं दृढतरं कुर्वता प्रधानमन्त्रिणा मोदिना टोक्यो नगरे जापानदेशस्य 16 प्रान्तानां राज्यपालैः सह सम्मिल्य राष्ट्रस्य तदन्तर्वर्ति प्रान्तानां च मध्ये सहयोगस्य सम्भावनाविषये विशिष्य स्वविचाराः प्रकटिताः। अत्र प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् राष्ट्रप्रान्तगत सहयोग संवर्धनं भारत-जापानदेशयोः मैत्र्याः महत्त्वपूर्णस्तम्भस्वरूपमस्ति इति। तेन विशदितं यद् अत एव 15 वार्षिके भारत-जापान शिखर सम्मेलने एतस्मिन् विषये पृथक्तया उपक्रमः आरब्धः इति। तावत् जापानयात्रायाः द्वितीये दिने ह्यः प्रधानमन्त्री नरेन्द्र मोदी जापानदेशीयेन स्वसमकक्षेण शिगेरू इशिबा इत्येतेन सह टोक्योतः सेन्दाई नगरं यावत् बुलेट् रेलयानेन यात्रामपि विहितवान्। यदा च प्रधानमन्त्री नरेन्द्र मोदी जापानदेशस्य सेन्दाई नगरं सम्प्राप्तवान् तदा तत्रत्याः जनाः मोदी सैन् स्वागत इत्येवं समुद्घोषैः सह तदीयम् अभिवादनमपि विहितवन्तः।
प्रधानमंत्री नरेंद्र मोदी गतदिने यूक्रेनदेशस्य राष्ट्रपतिना वोलोदिमिर् जेलेन्स्की इत्येतेन सह दूरभाषस्तरीयं संवादमपि साधितवान्। राष्ट्रपतिः जेलेन्स्की इत्यसौ तावत् यूक्रेनदेशेन सम्बद्धेषु साम्प्रतिकविषयेषु स्वविचारान् प्राकटयत्। प्रधानमन्त्रिणा मोदिना राष्ट्रपतिः जेलेन्स्की इत्येतस्मै धन्यवादं प्रदाय संघर्षस्य शान्तियुतसमाधानाय किं वा शीघ्रमेव पुनः शान्तेः संस्थापनाय भारतस्य दृढा चिरस्थायिनी च प्रतिबद्धता पुनरुद्घाटिता। एतस्मिन् विषये सर्वसम्भवं समर्थनमपि दातुं भारतस्य वचनं प्रधानमन्त्रिणा पुनरपि समुद्घुष्टम्। उभौ नेतारौ भारत-यूक्रेन-देशयोः मिथः द्विपक्षस्तरीयसहभागित्वस्य प्रगतिमपि समीक्षितवन्तौ। पारस्परिककल्याणपरेषु सर्वेषु क्षेत्रेषु च सहयोगसंवर्धनाय अपि सर्वविधोपायाः द्वयोः मध्ये चर्चितं गताः। तावत् उभौ एव देशौ परस्परं सम्पर्कं समेधयितुमपि विशिष्य सहमतौ अभवताम्। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11:15 सुविख्यातस्य मन की बात इत्यस्य कार्यक्रमस्य माध्यमेन स्वविचारं जनसमक्षं संविभाजयेत्। एतद्धि मासिकस्य कार्यक्रमस्य 25,000-तमं संस्करणं भवेत्। आकाशवाणी दूरदर्शनयोः सर्वाभिः वाहिनीभिः एतस्य कार्यक्रमस्य प्रत्यक्षतः प्रसारणं भवेत्। एतस्मिन् कार्यक्रमे न केवलं राष्ट्रीयविषयेषु प्रत्युत स्थानीयसामाजिकपरिवर्तनानि आलक्ष्य अपि चर्चा भवति इति सुविदितमेव। केन्द्रीय गृहमन्त्री अमित शाहः अद्य अहमदाबादनगरे जनरक्षकपरियोजनानाम् उद्घाटनं कुर्यात्। विविधेषु सार्वजनिककार्यक्रमेषु अपि असौ तत्र सम्मिलितः भवेत्। तावत् गृहमन्त्री प्रातः अहमदाबादनगरे ओगणज ग्रामे नवनिर्मितस्य नागर स्वास्थ्य केन्द्रस्य लोकार्पणं विदध्यात्। केन्द्रीय सूचना प्रविधि मंत्री अश्विनी वैष्णवः उत्तरप्रदेशस्य नोएडा नगरे भारतस्य टेम्पर्ड ग्लास इत्यस्य प्रथमं विनिर्माण संयन्त्रम् उद्घाटितवान्। एतस्मिन् अवसरे केन्द्रीयमन्त्री अवदत् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः मेक इन इंडिया इत्यस्य अधिभारतं निर्माणम् इत्येतस्य अभियानस्य अन्तर्गतं देशे विद्युद्विनिर्माणक्षमता गतेषु 11 वर्षेषु द्रुतगत्या वर्धिता अस्ति इति। अद्यावधि भारते टेम्पर्ड ग्लास इति अन्यदेशेभ्यः आयातितं भवति स्म। तावदधुना एतस्य संयन्त्रस्य समुद्घाटनात् परं भारते प्रतिवर्षं प्रायशः 2.5 कोटिसंख्याकानि टेम्पर्ड ग्लास इत्येतानि विनिर्मितानि भवेयुः। एक एक करके चाहे मोबाइल हो, लैपटॉप हो, सर्वर्स हो, हार्डवेयर के दूसरे कंपोनेंट्स हो, राउटर्स हो, उन सब की मैन्युफैक्चरिंग भारत में स्टार्ट हुई है। और हर एक आप देखेंगे 1 बाय 1 सभी कंपोनेंट्स भारत में बनने लगे हैं। आज जो मोबाइल फ़ोन में यूज़ होने वाला टेम्पर्ड ग्लास कवर होता है वो ये प्लांट का आज इनॉग्रेशन है। अब तक टेम्पर्ड ग्लास इंपोर्ट होते थे। इस प्लांट के यहाँ से मैन्युफैक्चर होने से करीब 2.5 करोड़ टेम्पर्ड ग्लास हर साल के भारत में बनने लगेंगे। तो स्टेप बाय स्टेप वैल्यू एडिशन भारत में बढ़ता जा रहा है और स्टेप बाय स्टेप पूरे देश में इलेक्ट्रॉनिक्स का एक पूरा इकोसिस्टम बनता जा रहा है। बिहार राज्यस्य दरभंगानगरे प्रधानमन्त्रिणं नरेन्द्रमोदिनम् अथ स्वर्गीयां तदीयां मातरं च आलक्ष्य विहितानाम् अनर्गलवक्तव्यानां विरुद्धं बिहारराज्यस्य भाजपा इति तद्दलीयाः नेतारः पटनानगरे मौनप्रदर्शनं विहितवन्तः। ततः वरिष्ठः भाजपादलीयः नेता रविशङ्करप्रसादः वार्ताहरान् विज्ञापयन् इण्डी इति दलसंयुतिम् एतस्मिन् प्रकरणे क्षमायाचनार्थं साक्षेपम् उक्तवान्। जम्मू कश्मीर हिमाचल प्रदेशयोः प्रचण्डवृष्ट्या पञ्जाबराज्ये अपि नद्यः क्षतिकारिकया तीव्रगत्या प्रवहन्ति। पञ्जाबराज्यस्य बहवः जनपदाः जलप्लवनेन दुष्प्रभाविताः लक्ष्यन्ते। निरन्तरवृष्ट्या गुरुदासपुरे फाजिल्का, रामदास, जालन्धर, अजनाला इत्येतेषु च जनपदेषु अपि जलप्लवमयी स्थितिः समुत्पन्ना अस्ति। चिराग शेट्टी, सात्विक साईराज इत्येतयोः युगलेन विश्व बैडमिंटन प्रतियोगितायां कांस्यपदकं विजितम्। प्रतियोगितायाम् एतस्यां वारद्वयं पदकविजेतृदलं भारतीययुगलम् एवं जातमस्ति। रुड़की स्थितस्य भारतीय प्रौद्योगिकी संस्थानस्य व्यवस्थापनाध्ययन विभागेन संस्कृत क्लब रुड़की इत्येतेन संस्कृतभारत्याः च संयुक्ततत्त्वावधाने 12 दिवसीया शिक्षक प्रशिक्षण कार्यशाला अनतिचिरमेव सफलतया सम्पन्ना।
वस्तुतः एतया कार्यशालया छात्रेषु संस्कृतभाषायाः भारतीयज्ञानपरम्परायाः च विषये रुचिः गौरवबोधः च समृद्धः। वस्तुतः संस्कृतशिक्षणक्रमे अभ्यासदृढतायै एतस्याः कार्यशालायाः आयोजनं जातमासीत्। IIT रुड़की ते तस्याः संस्थायाः निदेशकः डॉक्टर कमलकिशोरपन्तः अथ उत्तराखण्डस्य संस्कृतशिक्षानिदेशकः डॉक्टर आनन्दभारद्वाजः च कार्यशालायाः संरक्षकरूपेण प्रशिक्षणकार्यक्रमे विशिष्य उपस्थितौ अभवताम्। 12 दिवसीयायां शिक्षकप्रशिक्षणकार्यशालायां संस्कृतम् अधिगन्तुं तावत् रुड़की स्थिते भारतीयप्रौद्योगिकीसंस्थाने विशेषोत्साहः दृष्टिं गतः। अत्रत्ये शिक्षणक्रमे तावत् संस्कृतगीताभ्यासादीनाम् अपि क्रमः विशिष्टः प्रातीयत। ततः एव अङ्कितम् अंशमेकम् इह भवन्तः अपि पश्यन्तु। कीर्तिरार्जिता यस्य प्रणयनात् व्यासभास कालिदास बाणमुख्य कविभिः पठत संस्कृतम् वदत संस्कृतम् लसतु संस्कृतं चिरम् गृहे गृहे च पुनरपि। प्रियाः संस्कृतप्रियाः दर्शकाः, वार्तावल्याः 7,500तमाङ्कस्य पुनः प्रसारणं भवन्तः अद्य प्रातः नाम होरावध्यन्तः एव 7:30 द्रष्टुं शक्नुवन्ति। तावत् पश्यन्तु, एतेनैव पुनः प्रदर्श्यमाणेन अङ्केन सम्बद्धं प्रचारचलच्चित्रमेतत्। अथ माम् अनुज्ञापयन्तु। पुनरपि वार्तासंस्करणम् आनेतुं श्वः। नमो नमः। सप्रभावो धनस्य च सबके विचारों को, सबकी सभ्यता को लेने वाली कोई भाषा है तो वो संस्कृत भाषा है। संस्कृत भाषा और जो हमारी भारतीय भाषाएं हैं और उनमें खासकर संस्कृत की जब हम बात करेंगे, इनके महत्व को तो कोई नकार ही नहीं सकता।